करिए शुरुआत। सर्वनाम्मा तृतीया विभक्ति करण साधन सहयोगे तृतीया भाववाचक तृतीया जोई रहा था। खरी एक बार सर्वनाम ने छुई लई अने पछी आगळ जइए। त्रणेय लिंगों में सरखा अस्मद अने युष्मद में त्रणेय लिंगों में सरखा रूपो थाय छे। पहला अस्मद ने याद करी लईए। अलख अहम आवाम वयम माम मा आवाम नौ अस्मान्नहो मया आवाभ्याम अस्माभिः मह्यम में आवाभ्याम मह्यम में आवाभ्याम नौ अस्माभ्यम नहो मत मत आवाभ्याम अस्मत् अस्मद् मम मे आवयोः नौ अस्माकं नः मयि आवयोः अस्मासु। ठीक ही सा। गुरुजी नमस्ते। अहम् आवाम वयम् माम मा आवाम नौ अस्मान् नः मया आवाभ्याम आवाभिः नहीं अस्माभिः मह्यम मे आवाभ्याम नौ अस्मभ्यम नः मत मद आवाभ्याम अस्मत् अस्मद् मम मे आवयोः नौ अस्माकं नः मयि आवयोः अस्मासु। नरेश नरेश अहम् आवाम वयम् माम विकल्पे मा आवाम विकल्पे नौ अस्मान विकल्पे नः मया आवाभ्याम अस्माभिः मह्यम विकल्पे मे आवाभ्याम कल्पे नौ अस्मभ्यम मत विकल्पे मद आवाभ्याम अस्मत् विकल्पे अस्मद् मम विकल्पे मे आवयोः विकल्पे नौ अस्माकं नः मयि आवयोः अस्मासु। आवयोहो आवयोः अस्मासु। पायल। हाँ सर। अहम आवाम नौ अस्मान्नः मयि आवाभ्याम अस्माभिः मह्यम मे आवाभ्याम नौ अस्मभ्यम नः मत मद आवाभ्याम अस्मत् अस्मद् मम मे आवयोः नौ अस्माकं नः मयि आवयोः अस्मासु। पीना हाँ सर। अहम आवाम वयम् माम मा आवाम नौ अस्मान् नः मया आवाभ्याम अस्माभिः मह्यम मे आवाभ्याम नौ अस्मभ्यम नः मत मद आवाभ्याम अस्मत् अने अस्मद् मम मे आवयोः नौ अस्माकं नः मयि आवयोः अस्मासु। अटे अहम आवाम वयम् माम मा आवाम नौ अस्मान्नः
मया आवाभ्याम अस्मभिः, मह्यं मे आवाभ्याम नौ अस्मभ्यं नः, मद मद आवाभ्याम अस्मत् अस्मत्, मह्यं मे आवयोः नौ अस्माकं नः, मयि आवयोः अस्मासु। मम मे षष्ठी, मम मे आवयोः नौ अस्माकं नः, अनन्तरं युष्मत् पलक। त्वं युवां युयत्वां युवां वां युष्मान् वो त्वया युवाभ्यां युष्माभिः, तुभ्यं ते युवाभ्यां वां युष्माभ्यं वः, त्वत् त्वद् युवाभ्यां युष्मत् युष्मद्, तव ते युवयोः वां युष्माकं वः, त्वयि युवयोः युष्मासु। नरेश, त्वं युवां युयं, त्वां त्वा युवां वां युष्मान् वः, त्वया युवाभ्यां युष्माभिः, तुभ्यं ते युवाभ्यां वां युष्मभ्यं वः, त्वत् युवाभ्यां युष्मत् युष्मद्, तव ते युवयोः वां युष्माकं वः, त्वयि युवयोः युष्मासु। युवयोः, त्वयि युवयोः युष्मासु। आयर, हा सर। त्वं युवां युयं, त्वां त्वा युवां वां युष्मान् नः, न युष्मान् वः, त्वया युवाभ्यां युष्माभिः, तुभ्यं ते युवाभ्यां वां युष्मभ्यं वः, त्वत् त्वत् युवाभ्यां युष्मत् युष्मद्, तव ते युवयोः वां युष्माकं वः, त्वयि युवयोः युष्मासु। तीना, हा सर। त्वं युवां युयं, त्वां त्वा युवां वां युष्मान् वः, त्वया युवाभ्यां युष्माभिः, तुभ्यं ते युवाभ्यां वां युष्मभ्यां युष्मभ्यं वः, त्वत् त्वद् युवाभ्यां युष्मत् युष्मद्, तव ते युवयोः वां युष्माकं वः, त्वयि युवयोः युष्मासु। अति त्वं युवां युयं, त्वां त्वां त्वा युवां वां युष्मान् वः, त्वया युवाभ्यां युष्माभिः, तुभ्यं ते युवाभ्यां वां युष्मभ्यं वः, त्वत् त्वत् त्वद् युवाभ्यां युष्मत् युष्मद्, तव ते युवयोः वां युष्माकं वः, त्वयि युवयोः युष्मासु। जिगीषा, त्वं युवां युयं, नहीं, त्वं युवां युयं, त्वां त्वा युवां वां युष्मान् नः, नहीं वः, त्वया युवाभ्यां युष्माभिः, तुभ्यं ते युवाभ्यां
युवाभ्याम युष्मत् युष्मद् तव ते युवयोः वाम पलक किम पुल्लिंग कह कौ के कम कौकान केन काव्याम कही के न काव्याम कही कस्मै काव्याम के व्यह कस्मात् कस्माद् काव्याम के व्यह कस्य कयो हो केशाम कस्मिन कयो हो केशु नाइस कह कौ के कम कौ कान केन काव्याम कहि कस्मै काव्याम केभ्यः कस्मात् काव्याम केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु आय हाँ सर कह कौ के कम कौ कान केन काव्याम कैहि कस्मै काव्याम केभ्यः कस्मात् कस्माद् काव्याम केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु पीना हाँ सर कह कौ के कम कौ कान केन काभ्याम कहि कस्मै काभ्याम केभ्यः कस्मात् कस्माद् काभ्याम केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु अटे कह कौ के कम कौ कान केन काभ्याम कहि कस्मै काभ्याम केभ्यः कस्मात् कस्मात् काभ्याम केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु गीसा जी गुरुजी कह कौ के कम कौ कान केन ने केन काव्याम कहि कस्मै काव्याम केभ्यः कस्मात् कस्मात् काव्याम केभ्यः कस्य कयोः सर कयोः थे केशाम केशाम कस्मिन कयो हो केसु पलक न पुशकलिंग किम के कान ना किम कानी किम के कानी के व्यम कही कस्मै काव्याम के व्यह कस्मात् कस्मात् काव्याम के व्यह कस्य कयोः केषां कस्मिन् कयोः केषु नरेश किं के काने केन काव्यां कहि कस्मै काव्यां केभ्यः कस्मात् काव्यां केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु किं के कानि
किम के कानी केन काव्यम कैहि कस्मै काव्यम केभ्यः कस्मात् कस्माद् काव्यम केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु। पीना किम के कानी किम के कानी केन काव्यम कैहि कस्मै कस्मै काव्यम केभ्यः कस्मात् कस्माद् काव्यम केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु। अति किम के कानी केन काभ्याम कहि कस्मै काभ्याम केभ्यः कस्मात् कस्माद् काभ्याम केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु। एकिसा जी गुरुजी। किम के कानी केन काभ्याम कहि कस्मै काभ्याम केभ्यः कस्मात् कस्माद् काभ्याम केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु। पायल स्त्रीलिंग। हाँ सर। का के कहा काम के कहा कया काव्यम काभिः कस्यै काव्यम काभ्यः कस्याः काव्यम काभ्यः कस्याः कयोः काशाम कस्याम कयोः काशु। पलक। का कहा काम के का काव्यम काभिः कस्यै काव्यस्य काव्यम नरेश। का के कहा काम के कहा कया काव्यम का भी कस्य कस्य काव्यम काव्यः कस्याः काव्यम काव्यः कस्याः कयोः कासाम कस्याम कयोः कासु। पीना। हाँ सर। का के कहा काम के कहा कया काभ्याम काभिः कस्यै काभ्याम काभ्यः कस्याः काभ्याम काभ्यः कस्याः कयोः कासाम कस्याम कयोः कासु। ओके। का के कहा काम के कहा कया काभ्याम काभिः कस्यै काभ्याम काभ्यः कस्याः काभ्याम काभ्यः कस्याः कयोः कासाम कस्याम कयोः कासु। जिगीसा। जी गुरुजी। का के कहा काम के कहा कया काभ्याम काभिः कस्यै काभ्याम काभ्यः कस्याः काभ्याम काभ्यः कस्याः कयोः कासाम कस्याम कयोः कासु। एतत् पुल्लिंग। पायल। हाँ सर। एषः एतौ एते एनम
एतम एनौ एतौ एनान एतान एनेन एतेन एताभ्याम एतैः एतस्मै एताभ्याम एतेभ्यः एतस्मात् एतस्माद् एताभ्याम एतेभ्यः एतस्य एनयोः एतयोः एतेषाम् एतस्मिन् एनयोः एतयोः एतेषु पायल पलक ने तारु जी इंस्ट्रूमेंट आप ही दे पलक हाँ हाँ सर एषः एतौ एते एनम एतम एनौ एतौ एनान एतान एनेन एतेन एताभ्याम एतैः एतस्मै एताभ्याम एतेभ्यः एतस्मात् एतस्माद् एताभ्याम एतेभ्यः एतस्य एनयोः एतयोः एतेषाम् एतस्मिन् एनयोः एतयोः एतेषु नरेश एषः एतौ एते एनम एतम एतौ एनौ एतान एनान एतेन एनेन एताभ्याम एतैः एतस्मै एताभ्याम एतेभ्यः एतस्मात् एतस्माद् एताभ्याम एतेभ्यः एतस्य एनयोः एतयोः एनयोः एतयोः एतेषाम् एतस्मिन् एनयोः एतयोः एतेषु तृतीया एक वचन मा ए ने न ए ते न आखो न आखो न सेन पीना हाँ सर एषः एतौ एते एनम एतम एनौ एतौ एनान एतान एनेन एतेन एताभ्याम एतैः एतस्मै एताभ्याम एतेभ्यः एतस्मात् एतस्मात् एताभ्याम एतेभ्यः एतस्य एनयोः एतयोः एतेषाम् एतस्मिन् एनयोः एतयोः एतेषु एषः एतौ एते एनम एतम एनौ एतौ एनान एतान एनेन एतेन एताभ्याम एतैः एतस्मै एताभ्याम एतेभ्यः एतस्मात् एतस्माद् एताभ्याम एतेभ्यः एतस्य एतयोः अरे एनयोः एतयोः एतेषाम् एतस्मिन् एनयोः एतयोः एतेषु जी सर एषः नहीं एषः एतौ एते एनम एतम एनौ एतौ एनान एतान एनेन एतेन एताभ्याम एतै सराम एतै है एतै है एतस्मै एताभ्याम एतस्मात् एतस्मात् एताभ्याम एतेभ्यः एतस्य एनयोः एतयोः एतेषाम् एतस्मिन् एनयोः एतयोः एतेषु पायल न पुशकली हाँ सर एतत् एतद् एते एतानि एनत् एनद् एतत् एतद् एने एते एनानि एतानि एनेन एतेन एताभ्याम एतैः एतस्मै एताभ्याम एतेभ्यः एतस्मात् एतस्माद्
इताभ्याम इतेभ्यः इतस्य एनयोः एतयोः एतेषाम् एतस्मिन् एनयोः एतयोः एतेषु एतत् एतद् एते एतानि एनत् एनद् एतत् एतद् एने एते एनानि एतानि एनेन एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एतस्माद् एताभ्याम् एतेभ्यः एतस्य एनयोः एतयोः एतेषाम् एतस्मिन् एनयोः एतयोः एतेषु नरेश एतत् एतत् एते एतानि एतत् एतत् एते एतानि एनेन एनेन एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एतस्माद् एताभ्याम् एतेभ्यः एतस्य एनयोः एनयोः एतयोः एतेषाम् एतस्मिन् एनयोः एतयोः एतेषु एतत् एतद् एते एतानि एनत् एनद् एतत् एतद् एने एते एनानि एतानि एनेन एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एतस्मात् एताभ्याम् एतेभ्यः एतस्य एनयोः एतयोः एतेषाम् एतस्मिन् एनयोः एतयोः एतेषु एतत् एतद् एते एतानि एनत् एनद् एतत् एतद् एते एने एते एतानि एनेन एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एतस्माद् अरे एतस्मात् एताभ्याम् एतेभ्यः एतस्य एनयोः एतयोः एतेषाम् एतस्मिन् एनयोः एतयोः एतेषु जिगीसा जी गुरुजी एतत् एतद् एते एतानि एनत् एनद् एतत् एतद् एने एते एतानि एतानि नै एतानि एतानि एनेन एतेन एताभ्याम् एतैः एम बुलवानो सर एतस्मै एताभ्याम् एतेभ्यः एतेभ्यः हा एतेभ्यः एतस्मात् एतस्मात् एताभ्याम् एतेभ्यः एतस्य एनयोः एतयोः एतेषाम् एतस्मिन् एनयोः एतयोः एतेषु फायर स्पेलिंग हाँ सर एषा एते एताः एनाम एताम एने एते एनाः एताः एनया एतया एताभ्याम एताभिः एतस्यै एताभ्याम एताभ्यः एतस्याः एताभ्याम एताभ्यः एतस्याः एनयोः एतयोः एतासाम्
एतस्याम, एनयोः, एतयोः, एतासु। पलक। एषा, एने, एते, एनः, एताः, एनया, एतया, एताभ्याम्, एताभिः, एतस्यै, एताभ्याम्, एताभ्यः, एतस्याः, एताभ्याम्, एताभ्यः, एतस्याः, एनयोः, एतयोः, एतासाम्, एतस्याम्, एनयोः, एतयोः, एतासु। पीना। एषा, एते, एताः, एनाम्, एताम्, एने, एते, एनाः, एताः, एनया, एतया, एताभ्याम्, एताभिः, एतस्यै, एताभ्याम्, एताभ्यः, एतस्याः, एताभ्याम्, एताभ्यः, एतस्याः, एनयोः, एतयोः, एतासाम्, एतस्याम्, एनयोः, एतयोः, एतासु। नरेश। एषा, एते, एताः, एताम्, एनाम्, एते, एने, एताः, एनाः, एतया, एनया, एताभ्याम्, एताभिः, एतस्यै, एताभ्याम्, एताभ्यः, एतस्याः, एताभ्याम्, एताभ्यः, एतस्याः, एतयोः, एनयोः, एतासाम्, एतस्याम्, एतयोः, एनयोः, एतासु। पति। एषा, एते, एताः, एनाम्, एताम्, एने, एते, एनाः, एताः, एनया, एतया, एताभ्याम्, एताभिः, एतस्यै, एताभ्याम्, एताभ्यः, एतस्याः, एताभ्याम्, एताभ्यः, एतस्याः, एतयोः, एनयोः, एतयोः, एतासाम्, एतस्याम्, एनयोः, एतयोः, एतासु। एषा, एते, एताः, एनाम्, एताम्, एने, एते, एनः, एताः, एनया, एतया, एताभ्याम्, एताभिः, एतस्मै, एताभ्याम्, एताभ्यः, एतस्या, एताभ्याम्, एताभ्यः, एतस्या, एतस्याः, एनयोः, एतयोः, एतस्मान्, एतासाम्, एतस्याम्, एनयोः, एतयोः, एतासु। चतुर्थी एकवचन। चतुर्थी एकवचन सृष्टि। चतुर्थी एतस्य। जी गुरुजी। एतस्यै, एताभ्याम्, एताभ्यः। जोड़े कौन बैठू? कोई नहीं सर, मम्मी आया था। वायर तद पुल्लिंग। हाँ सर। सह, तौ, ते, तम, तौ, तान, तेन, ताभ्यां, तैः, तस्मै, ताभ्यां, तेभ्यः, तस्मात्, तस्मात्, ताभ्यां, तेभ्यः, तस्य, तयोः, तेषां, तस्मिन्, तयोः, तेषु। सः, तौ, ते, तं, तौ, तान, तेन, ताभ्यां, तैः, तस्मै, ताभ्यां, तेभ्यः,
तस्मात् तस्माद् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु नरेश सह तौ ते तम तौ तान तेन ताभ्यां तम तौ तान नहलन तान तान तेन ताभ्यां तेभ्यः तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु हा तस्मिन् तयोः तेषु पीना सः तौ ते तं तौ तान् तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् तस्माद् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु सः तौ ते सः तौ ते तं तौ तान् तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु सः तौ ते तं तौ तान् तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु न पूछकले हाँ सर तत् तद् ते तानि तत् तद् ते तानि तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु तत् तद् ते तानि तत् तद् ते तानि तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु नरेश तत् तद् ते तानि तत् ते तद् ते तानि तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् तस्माद् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु षष्ठी खाली तस्य तस्य नहीं षष्ठी तस्य तस्य पार्टी तत् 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 ते तानि तत् तत् ते तानि तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् तस्मात् ताभ्यां तेषां तेभ्यः तस्मात् तस्मात् ताभ्यां तेभ्य तस्य तयोः तेषां तस्मिन् तयोः तेषु तत् तद् ते तानि तत् तद् ते तानि तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः
तस्मात् तस्मात् ताभ्याम् तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु जिज्ञासा जी गुरुजी तत् तत् ते तानि तत् तत् ते तानि तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु पायल स्त्रीलिंग हाँ सर सा ते ताहा ताम ते ताहा तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तासां तस्यां तयोः तासु अलग सा ते ताहा ताम ते ताहा तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तासां तस्यां तयोः तासु नरेश सा ते ताहा ताम ते ताहा तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तासां तस्यां तयोः तासु हसु सा ते ताहा ताम ते ताहा तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तासां तस्यां तयोः तासु पति सा ते ताहा ताम ते ताहा तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तेषां आसाम हरे तासां तस्याः तयोः तासु तस्यां तयोः तासु तस्यां तयोः तासु चिकित्सा गुरुजी सा ते ताहा ताम ते ताहा तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयो नहीं तयोः तासां तस्यां तयोः तासु आया भवत पुल्लिंग भवान भवन्तौ भवन्तः भवन भवन्तौ भवन्तः भवन्तं भवन्तौ भवतः भवता भवद्भ्यां भवद्भिः भवते भवद्भ्यां भवद्भ्यः भवतः भवद्भ्यां भवद्भ्यः भवतः भवतोः भवतां भवति भवतोः भवत्सु सर्वच्च संबोधन चलसे पलक भवान भवन्तौ भवन्तः भवन भवन्तौ भवन्तः भवन्तं भवन्तौ भवतः भवता भवद्भ्यां भवद्भिः भवते भवद्भ्यां भवद्भ्यः भवतः भवद्भ्यां भवद्भ्यः भवतः भवतोः भवतां भवति भवतोः भवत्सु
नरेश भवान भवन्तौ भवन्तः भवन्तम भवन्तौ भवतः भवता भवद्भ्यां भवद्भिः भवते भवद्भ्यां भवद्भ्यः भवतः भवद्भ्यां भवद्भ्यः भवतः भवतोः भवताम भवती भवतोः भवत्सु भवन भवन्तौ भवन्तः पीना हासन भवान भवन्तौ भवन्तः भवन भवन्तौ भवन्तः भवन्तम भवन्तौ भवतः भवता भवद्भ्यां भवद्भिः भवते भवद्भ्यां भवद्भ्यः भवतः भवद्भ्यां भवद्भ्यः भवतः भवतोः भवताम भवति भवतोः भवत्सु भवति भवान भवन्तौ भवन्तः भवन भवन्तौ भवन्तः भवन्तम भवन्तौ भवतः भवता भवद्भ्यां भवद्भिः भवते भवद्भ्यां भवद्भ्यः भवतः भवद्भ्यां भवद्भ्यः भवतः भवतौ भवतोः भवतां भवति भवतोः भवत्सु जी भी सर जी गुरु जी भवान भवन्तौ भवन्तः भवन भवन्तौ भवन्तः भवन्तम भवन्तौ नहीं भवन्तम भवन्तौ भवतः भवता भवद्भ्यां भवद्भिः भवते भवद्भ्यां भवद्भ्यः भवतः नहीं भवतः भवद्भ्यां भवद्भ्यः भवतः भवतोः भवतां भवति भवतोः भवत्सु पायल नपुंसक लिंग अरे स्त्रीलिंग हाँ सर भवती भवत्यौ भवत्यः भवतीं भवत्यौ भवतीः भवत्या भवतीभ्यां भवतीभिः भवत्यै भवतीभ्यां भवतीभ्यः भवत्याः भवतीभ्यां भवतीभ्यः भवत्याः भवत्योः भवतीनां भवत्यां भवत्योः भवतीषु भवति भवत्यौ भवत्यः भवति भवत्यौ भवत्यः भवति भवत्यौ भवत्यः भवतीं भवत्यौ भवतीः भवत्या भवतीभ्यां भवतीभिः भवत्यै भवतीभ्यां भवतीभ्यः भवत्याः भवतीभ्यां भवतीभ्यः भवत्याः भवत्योः भवतीनां भवत्यां भवत्योः भवतीषु नरेश भवति भवत्यौ भवत्यः भवतीं भवत्यौ भवतीः भवत्या भवतीभ्यां भवतीभिः भवत्यै भवतीभ्यां भवतीभ्यः भवत्याः भवतीभ्यां भवतीभ्यः भवत्याः भवत्योः भवतीनां भवत्यां भवत्योः भवतीषु भवति भवत्यौ भवत्यः भवति भवत्यौ भवत्यः भवतीं भवत्यौ भवतीः भवत्या भवतीभ्यां भवतीभिः भवत्यै भवतीभ्यां भवतीभ्यः भवत्याः भवतीभ्यां भवतीभ्यः भवत्याः भवत्योः भवतीनां भवत्यां
भवत्योः भवतिषु भवति भवत्यौ भवत्यः भवति भवति भवत्यौ भवत्यः भवतीं भवत्यौ भवति भवत्यः भवतीं भवत्यौ भवतीः भवत्याः भवतीभ्यां भवतीभिः भवत्या तृतीया भवत्या भवतीभ्यां भवतीभिः भवत्यै भवतीभ्यां भवतीभ्यः भवत्याः भवतीभ्यां भवतीभ्यः भवत्याः भवत्योः भवतीनां भवत्यासु भवत्योः भवतीषु क्या बोले थे भवत्याः भवत्योः भवतीनां भवत्यां भवत्योः भवतीषु जी सर जी गुरुजी भवति भवत्यो भवत्यः भवति भवत्यो भवत्यः भवतीं भवत्यो भवतीः भवत्या भवतीभ्यां भवतीभिः भवत्यै भवतीभ्यां भवतीभ्यः भवत्याः भवतीभ्यां भवतीभ्यः भवत्याः भवत्योः भवतीनां भवत्यां भवत्योः भवतीषु नपुंसक लिंग क्या थी कार्य तू पण हाल महात्मा नहीं आव तू या द्विवचन में भवंती दीर्घ अने बहुवचन में प्रथम विभक्ति बहुवचन में भवंती ह्रस्व थी जैसे नपुंसक लिंग आयु नपुंलिंग छोड़िए एक सौ पंचासी आपणे छेले त्यांथी अटक्या छीए सर्वनाम तृतीय विभक्ति पायल हाँ सर सह मया अरे हाँ सह मया सह गच्छति बोलू हाँ हाँ सह मया सह गच्छति सह भवता भवता सह गच्छति सह गच्छति हाँ सर सह भवत्या सह गच्छति सह तेन सह गच्छति सह एतेन सह गच्छति सह तया सह गच्छति सह त्वया सह गच्छति सह एतया सह गच्छति सह अस्माभिः सह गच्छति सह भवद्भिः सह गच्छति सह युष्माभिः सह गच्छति सह भवतीभिः सह गच्छति सह तैः छात्रैः सह गच्छति सह ताभिः बालिकाभिः सह गच्छति सह एताभ्यां सह गच्छति सह आवाभ्यां सह गच्छति सह युवाभ्यां सह गच्छति सह भक्ताभ्यां सह गच्छति
सह भवतीभ्याम सह गच्छति अने सह ताभ्याम सह गच्छति। पलक सह मया सह गच्छति सह भवता सह गच्छति सह भवत्या सह गच्छति सह तेन सह गच्छति सह एतेन सह गच्छति सह त्वया न सह त्वया सह गच्छति सह त्वया सह गच्छति सह एतया सह गच्छति सह अस्माभिः हाँ अस्मिः सह गच्छति सह भवद्भिः सह गच्छति सह युष्माभिः सह गच्छति सह भवद्भिः न भवतीभिः सह गच्छति सह तैः छात्रैः सह गच्छति सह ताभिः बालिकाभिः हाँ सह ताभिः बालिकाभिः सह गच्छति सह एताभ्यां सह गच्छति सह आवाभ्यां सह गच्छति सह युवाभ्यां सह गच्छति सह भक्ताभ्यां सह गच्छति सह भवताभ्यां सह गच्छति सह ताभ्यां सह गच्छति सह मया सह गच्छति सह भवता सह गच्छति सह भवत्या सह गच्छति सह तेन सह गच्छति सह एतेन सह गच्छति सह तया सह गच्छति सह त्वया सह गच्छति सह एतया सह गच्छति सह अस्माभिः सह गच्छति सह भवद्भिः सह गच्छति सह युष्माभिः सह गच्छति सह भवतीभिः सह गच्छति सह तैः छात्रैः सह गच्छति सह ताभिः बालिकाभिः सह गच्छति सह एताभ्यां सह गच्छति सह आवाभ्यां सह गच्छति सह युवाभ्यां सह गच्छति सह भक्ताभ्यां सह गच्छति सह भवतीभ्यां सह गच्छति सह ताभ्यां सह गच्छति। नरेश सह मया सह गच्छति सह भवता सह गच्छति सह भवत्या सह गच्छति सह तेन सह गच्छति सह एतेन सह गच्छति सह तया सह गच्छति सह त्वया सह गच्छति सह एतया सह गच्छति सह अस्माभिः सह गच्छति सह भवद्भिः सह गच्छति सह युष्माभिः सह गच्छति सह भवन् भवतीभिः सह गच्छति सह तैः सह गच्छति तैः छात्रैः सह तैः छात्रैः सह गच्छति सह ताभिः बालिकाः सह गच्छति बालिकाभिः सह गच्छति सह एताभ्यां सह गच्छति सह आवाभ्यां सह गच्छति सह युवाभ्यां सह गच्छति सह भवतीभ्यां सह गच्छति सह भवत्याभ्यां सह गच्छति सह भवतीभ्यां सह गच्छति सह ताभ्यां सह गच्छति। सह मया सह गच्छति सह भवता सह गच्छति सह भवत्या सह गच्छति सह तया सह गच्छति सह एतया सह गच्छति तेन सह गच्छति सह एतया सह गच्छति एतेन सह गच्छति सह
तया सह गच्छति सह त्वया सह गच्छति सह एतया सह गच्छति सह अस्माभिः अस्माभिः सह गच्छति सह भवताभ्यः भवद्भ्यः भवद्भ्यः सह गच्छति भवद्भिः सह गच्छति सह युष्माभिः सह गच्छति सह भवत्यः भवतीभिः भवतीभिः सह गच्छति सह तैः छात्रे छात्रैः सह गच्छति सह ताभिः बालिकाभिः सह गच्छति सह एताभ्यां सह एताभ्यां सह गच्छति सह आवाभ्यां सह गच्छति सह युवाभ्यां सह गच्छति सह भक्ताभ्यां सह गच्छति सह भवत्यौ भवतीभ्यां भवतीभ्यां सह गच्छति सह आपणिजतु ताभ्यां सह ताभ्यां सह गच्छति ठीक सा जी गुरुजी हम्म सह माया सह गच्छति सह भवता सह गच्छति सह भवत्या सह गच्छति सह तेन सह गच्छति सह एतेन सह गच्छति सह त्वया सह त्वया सह गच्छति सह त्वया सह गच्छति सह एतया सह गच्छति अच्छी सर सह अस्माभिः सह गच्छति सह भवद्भिः गच्छति आगच्छति सह भवद्भिः गच्छति सह युष्माभिः गच्छति युष्माभिः सह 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 तो बोली सर बच्चे सह तो खाई जाए छे सह तो सह तो बोलो अरे अरे आगा सह सह पाछळ सह बोलू जरा सांभ हाँ सह भवती भी सह गच्छति सह छात्रे सह गच्छति सह छात्रैः सह छात्रैः सह गच्छति सह ताः सर तौ कुतः बालिकाभिः सह गच्छति ताभिः बालिकाभिः सह गच्छति सह एताभ्यां सह गच्छति सह आवा सर युवाभ्यां युवाभ्यां सह गच्छति सर आवाभ्यां बरोबर सह भक्ताभ्यां सह गच्छति सह भवतीभ्यां सह गच्छति सह ताभ्यां सह गच्छति शुभरात्रि शुभरात्रि सर शुभरात्रि सर शुभरात्रि।